ॐ श्री गणेशाय नमः। अथ श्री प्रदोष स्तोत्रम्। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर्बिल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः। तत्पूजाविरताः कदापि न भवन्त्येवामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः सङ्गाराधन साधनादिविमुखो भूभाररूपः परं तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शङ्कर स्मर हर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्ष्यभूषोत्सवः। जिह्वा शङ्कर नाम रूप सुसुधा पुरादरास्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापार तरंग संग ततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष मां रक्षं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे। लोके शाङ्कर संगतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम्। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्कर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरे सम्पूज्य जातोत्सवाः। तत्पूजा विरतः कदापि न भवन् तेवामृतास्वादने को वा शाद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महा पापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः। संगाराधन साधनादि विमुखो भूभार रूपः परम तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलय प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा सन्तोषैर्धनधान्यदार विभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शङ्कर स्मर हर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्ष्यभूषोत्सवः जिह्वा शङ्कर नाम रूप सुसुधा पुरादरास्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्काल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परि त्याज्यं शिवाराधनम्। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तदवन्नान्य विशेष नियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत्। पापापार महाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्कर पदाम्बुज पूजनं च। कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरे संपूज्य जातोत्सवाः। तत पूजा विरतः कदापि न भवन् तेवामृता स्वादने। को वा शाद्विरतः प्रमोद विरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः। सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च। त्यक्त्वा केवलमन्त्यजानपि महा पापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः सङ्गाराधन साधनादिविमुखो भूभाररूपः परं। तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना। ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः। तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्कर परः सायं शिवाराधकः। तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः। तत्सन्तान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा। सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर। व्याहरैर्हर शङ्कर स्मर हर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः। क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने। बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमन्दान्वितैः। कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे। यः सायमीशार्चन ध्यात्वानंद घनो विभूति कवचो रुद्राक्ष भूषोत्सवः। जिह्वा शंकर नाम रूप सुसुधा पुरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत साहस्य सायं मुहुः। वासः स्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नंदापार तरंग संग ततनुर्भूति प्रभाभूषितः। रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष मां रक्षं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः। धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं। सायङ्काल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम्। कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे। लोके शाङ्कर सङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः। तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परि त्याज्यं शिवाराधनम्। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरे सम्पूज्य जातोत्सवाः। तत्पूजा विरतः कदापि न भवन् तेवामृता स्वादने को वा शाद्विरतः प्रमोद विरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महा पापाश्रयान् दुर्मुखान्। दुरवीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं पिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः सङ्गाराधनसाधनादिविमुखो भूभाररूपः परं। तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शङ्कर स्मर हर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्ष्यभूषोत्सवः। जिह्वा शङ्कर नाम रूप सुसुधा पूरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः। वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः। रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधूसंयुताः। धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं। सायङ्काल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं। कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे। लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा। धारः सुराराधितः। तत्पादाम्बुज पूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परि त्याज्यं शिवाराधनम्। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरे संपूज्य जातोत्सवाः। तत्पूजा विरतः कदापि न भवन् तेवामृता स्वादने को वा शाद्विरतः प्रमोद विरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महा पापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः सङ्गाराधन साधनादिविमुखो भूभाररूपः परं। तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्कर परः सायं शिवाराधकः। तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः। तत्सन्तान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शङ्कर स्मर हर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा। कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्कर नाम रूप सुसुधा पुरादरास्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायङ्काल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे। लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परि त्याज्यं शिवाराधनं। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये श्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरे सम्पूज्य जातोत्सवाः। तत्पूजा विरतः कदापि न भवन् तेवामृतास्वादने। को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महा पापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः सङ्गाराधनसाधनादिविमुखो भूभाररूपः परं तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः। तत्सन्तानसमृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः। नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शङ्कर स्मर हर त्राहीत्यमन्दोत्सवः। सङ्गस्तेन ममास्तु सन्ततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शङ्कर नाम रूप सुसुधा पूरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः। रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधूसंयुताः। धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं। सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं। कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च संप्राप्यते। संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे। लोकेशाङ्कर संगतिः खलु सदा सायं शिवाराधना। ध्यानाय प्रभवत्यवश्यमसकृत तत्संगतेस्तत्फलं। सा यस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः। तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां। किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो। न स्यादेव ततः कदापि न परि त्याज्यं शिवाराधनम्। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः। तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत्। पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन। पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिताभिरभङ्गुरार्थैः प्रस्तौति शंकर पदाम्बुज पूजनं च। कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा। देवास्तावदुमासहाय चरणा भोजं प्रदोषे मुहुर्। बिल्वाद्यः कुसुमेश्च चन्दनवरे संपूज्य जातोत्सवाः। तत्पूजा विरतः कदापि न भवन् तेवामृता स्वादने। को वा साद्विरतः प्रमोद विरतः को वा जगन्मण्डले। कः प्राणी गणनाथ नाथ चरणां भोजार्चनानादरः। सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च। त्यक्त्वा केवलमन्त्यजानपि महा पापाश्रयान् दुर्मुखान्। दुर्वीर्यान् दुरदृष्टिकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं। पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः। सङ्गाराधन साधनादिविमुखो भूभाररूपः परं। तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना। ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः। तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः। ब्रह्माण्डानि पुनाति शङ्कर परः सायं शिवाराधकः। तत्तातः सुकृती सती च जननी सत्सोदरो ब्राह्मणः। तत्सन्तान समृद्धिरप्यनुदिनं तस्या विवृद्धिः सदा। सन्तोषैर्धनधान्यदार विभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे। तस्मै नमः सर्वदा। यः सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हर शंकर स्मर हर त्राहीत्यमन्दोत्सवः। संगस्तेन ममास्तु संततमुमा कान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनैः बिल्वैरप्यमलैर्मन्दविलसद् गन्धैर्मन्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः। जिह्वा शंकर नाम रूप सुसुधा पूरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः। वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं। सायङ्काल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम्। कुम्भीपाकमपुत्पेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमज्जनैरनुदिनं तिष्ठन्ति बम्बारवे। लोके शङ्कर सङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत् तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति। आकल्पं यदि धर्मकोटिभिरहो रात्रं च योनीयतां किं तः सायमुसाहसाय चरणां भोजार्चनं चेद्भवेत्। पातिव्रत्यसमं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परि त्याज्यं शिवाराधनम्। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि। तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि।